ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಪವಿತ್ರ ಧನುರ್ಮಾಸದ ಕೊನೆಯ ಸೋಮವಾರ. ಧನುರ್ಮಾಸದ ಕೊನೆಯ ಸೋಮವಾರದ ಈ ದಿನ ನಾವು ಶಿವದೇವರಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯವಾದ ಬಿಲ್ವಪತ್ರೆಯ ಒಂದು ಅತ್ಯಂತ ಅದ್ಭುತ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿ ವಿಶ್ವಾಸದಿಂದ ಕೇಳಿದ್ರೆ 1000 ಜನರಿಗೆ ಅನ್ನದಾನ ಮಾಡಿದ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಸಹಸ್ರ ಉಪನಯನ ಮಾಡಿದ ಫಲ ಸಿಗ್ತದೆ. ಅನೇಕ ಜನ್ಮಗಳಲ್ಲಿ ಮಾಡಿದ ಪಾಪ ನಾಶವಾಗಿ ಹೋಗ್ತದೆ ಮತ್ತು 100 ಅಶ್ವಮೇಧಯಾಗ ಮಾಡಿದಷ್ಟೇ ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ಕೇಳಿ. ಈ ದಿನ ಈ ಮಂತ್ರ ಕೇಳುವ ಜೊತೆ ಶಿವಲಿಂಗಕ್ಕೆ ಒಂದು ಬಿಲ್ವಪತ್ರೆಯನ್ನು ನಂಬಿಕೆ ಮತ್ತು ಭಕ್ತಿಯಿಂದ ಅರ್ಪಿಸಿ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಧನುರ್ಮಾಸದ ಬಗ್ಗೆ ಇನ್ನೂ ಹೆಚ್ಚು ಮಾಹಿತಿಯನ್ನು ತಿಳ್ಕೊಳ್ಳುವ. ಈ ಮಾಸದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಮತ್ತು ಬಲರಾಮ ದೇವರು ಸಂದೀಪನಿ ಮುನಿಗಳ ಆಶ್ರಮಕ್ಕೆ ಹೋಗಿ 64 ದಿನಗಳಲ್ಲಿ 64 ವಿದ್ಯೆಗಳನ್ನು ಕಲ್ತಿದ್ರು. ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಮತ್ತು ಬಲರಾಮ ದೇವರು ದೇವರಾಗಿದ್ರು ಮತ್ತು ಅವರಿಗೆ ಎಲ್ಲ ವಿದ್ಯೆ ಗೊತ್ತಿತ್ತು. ಆದರೂ ಅವರು ಗುರುಕುಲಕ್ಕೆ ಹೋಗಿ ಶಿಕ್ಷಣವನ್ನು ಪಡ್ಕೊಂಡ್ರು. ಹೀಗೆ ಮಾಡಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಮತ್ತು ಬಲರಾಮ ದೇವರು ನಮಗೆ ಒಂದು ಸಂದೇಶವನ್ನು ಕೊಡ್ತಿದ್ದಾರೆ. ಯಾರು ಎಷ್ಟೇ ಶ್ರೇಷ್ಠ ಮತ್ತು ಬುದ್ಧಿವಂತರಾಗಿದ್ರೂ ಜೀವನದಲ್ಲಿ ಕಲಿಯುವುದನ್ನು ಬಿಡಬಾರ್ದು ಅಂತ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಪುಷ್ಯ ಮಾಸ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮುಕುಂದ್ ಹುಲ್ಸ್ವರ್. ಮುಕುಂದ್ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಧನುರ್ಮಾಸದಲ್ಲಿ ಯಾವಾಗ ನಿದ್ದೆಯಿಂದ ಎದ್ದೇಳಬೇಕು? ಎ, ಬ್ರಹ್ಮ ಮುಹೂರ್ತದಲ್ಲಿ, ಬಿ, ವಿಷ್ಣು ಮುಹೂರ್ತದಲ್ಲಿ, ಸಿ, ಶಿವ ಮುಹೂರ್ತದಲ್ಲಿ, ಡಿ, ಅಗ್ನಿ ಮುಹೂರ್ತದಲ್ಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶಿವಪ್ರಿಯ ಬಿಲ್ವ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಶಿವದೇವ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. ಅನ್ನದಾನ ಸಹಸ್ರೇಷು ಸಹಸ್ರೋಪನಯನಂ ತಥಾ ಅನೇಕ ಜನ್ಮ ಪಾಪಾನಿ ಏಕ ಬಿಲ್ವಂ ಶಿವಾರ್ಪಣಂ ದಂತಿಕೋಟಿ ಸಹಸ್ರೇಷು ಅಶ್ವಮೇಧ ಶತಕೃತೌ. अन्नदानसहस्रेषु सहस्रोपनयनं तथा अनेकजन्मपापानि एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतकृतौ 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 अन्नदानसहस्रेषु सहस्रोपनयनं तथा। अनेकजन्मपापानि एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतकृतौ। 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 अन्नदानसहस्रेषु सहस्रोपनयनं तथा। अनेकजन्मपापानि एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतकृतौ।